अथ 23 सर्गः। ततः समुपजिघ्रन्ति कपिराजस्य तन्मुखम् पतिम् लोकश्रुता तारामृतम् वचनमब्रवीत्। शेषे त्वम् विषमे दुःखमकृत्वा वचनम् मम उपलोपचिते वीरसुदुःखे वसुधातले। मत्तः प्रियतरा नूनम् वानरेन्द्रमहीतव शेषे हिताम् परिष्वज्य माम् च न प्रतिभाषसे। सुग्रीवस्य वशम् प्राप्तो विधिरेष भवत्यहो सुग्रीव एव विक्रान्तो वीरसाहसिकप्रिया। ऋक्षवानरमुख्यास्त्वाम् बलिनम् पर्युपासते तेषाम् विलपितम् कृच्छ्रमङ्गदस्य च शोचतः। मम चेमा गिरः श्रुत्वा किम् त्वम् न प्रतिबुध्यसे। इदम् तद्वीरशयनम् तत्र शेषे हतो युधि शायिता निहता यत्र त्वयैव रिपवः पुरा। विशुद्धसत्त्वाभिजनप्रिययुद्ध मम प्रिया मामनाथाम् विहायैकाम् गतस्त्वमसि मानद। शूराय न प्रदातव्या कन्या खलु विपश्चिता शूरभार्याम् हताम् पश्य सद्यो माम् विधवाम् कृताम्। अवभग्नश्च मे मानो भग्ना मे शाश्वती गतिः अगाधे च निमग्नास्मि विपुले शोकसागरे। अश्मसारमयम् नूनमिदम् मे हृदयम् दृढम् भर्तारम् निहतम् दृष्ट्वा यन्नाद्य शतधा कृतम्। सुहृच्चैव च भर्ता च प्रकृत्या च मम प्रियः प्रहारे च पराक्रान्तः शूरः पञ्चत्वमागतः। पतिहीना तु या नारी कामम् भवतु पुत्रिणी धनधान्यसमृद्धापि विधवेत्युच्यते जनैः। स्वगात्रप्रभवे वीरशेषे रुधिरमण्डले कृमिरागपरिस्तोमे स्वकीये शयने यथा। रेणुशोणितसंवीतम् गात्रम् तव समन्ततः परिरब्धुम् न शक्नोमि भुजाभ्याम् प्लवगर्षभा। कृतकृत्योऽद्य सुग्रीवो वैरेऽस्मिन्नति दारुणे यस्य रामविमुक्तेन हृतमेकेषुणा भयम्। शरेण हृदि लग्नेन गात्रसंस्पर्शने तव वार्यामि त्वाम् निरीक्षन्ति त्वयि पञ्चत्वमागते। उद्बबर्हशरम् नीलस्तस्य गात्रगतम् तदा गिरिगह्वरसंलीनम् दीप्तमाशीविषम् यथा। तस्य निष्कृष्यमाणस्य बाणस्यापि बभूद्युतिः अस्तमस्तकसमृद्धरश्मेर्दिनकरादिव। पेतुः क्षतजधारास्तु व्रणेभ्यस्तस्य सर्वशः ताम्रगैरिकसम्पृक्ता धारा इव धराधरात्। अवकीर्णम् विमार्जन्ति भर्तारम् रणरेणुना अस्त्रैर्नयनजैः शूरम् शिशे चास्त्रसमाहतम्। रुधिरोक्षितसर्वाङ्गम् दृष्ट्वा विनिहतम् पतिम् उवाच तारा पिङ्गाक्षम् पुत्रमङ्गदमङ्गना। अवस्थाम् पश्चिमाम् पश्य पितुः पुत्रसुदारुणा सम्प्रसक्तस्य वैरस्य गतोऽन्तः पापकर्मणा। बालसूर्योज्ज्वलतनुम् प्रयातम् यमसादनम् अभिवादय राजानम् पितरम् पुत्रमानदम्। एवमुक्तः समुत्थाय जग्राहचरणौ पितुः भुजाभ्याम् पीनवृत्ताभ्यामङ्गदोऽहमिति ब्रुवन्। अभिवादयमानम् त्वामङ्गदम् त्वम् यथा पुरा दीर्घायुर्भव पुत्रेति किमर्थम् नाभिभाषसे। अहम् पुत्रसहायात् त्वामुपासे गतचेतनम् सिंहेन पातितम् सद्यो गौः सवत्सेव गोवृषम्। इष्ट्वा सङ्ग्रामयज्ञेन रामप्रहरणाम्भसा तस्मिन्नवभृथे स्नातः कथम् पत्न्या मया विना। या दत्ता देवराजेन तव तुष्टेन संयुगे शातकौम्भीम् प्रियाम् मालाम् ताम् ते पश्यामि नेह किम्। राज्यश्रीर्न जहाति त्वाम् गतासुमपि मानदा सूर्यस्यावर्तमानस्य शैलराजमिव प्रभा। न मे वचः पथ्यमिदम् त्वया कृतम् न चास्मि शक्ता हि निवारणे तव। हता सपुत्रास्मि हतेन संयुगे सह त्वया श्रीर्विजहाति मामपि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये
किष्किन्धाकाण्डे 23 सर्गः।